हरि ओम। चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनं। नमोस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोस्तु रुद्रेन्द्रयमानिलेभ्यः नमोस्तु चन्द्रार्कमरुद्गणेभ्यः। जयत्यतिबलो रामो लक्ष्मणश्च महाबलः राजाजितसुग्रीवो राघवेणाभिपालितः। दासोऽहं कौसलेन्द्रस्य रामस्याकृष्टकर्मणः हनूमान् शत्रुसैन्यानां निहन्ता मारुतात्मजः। यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकं। जयन्ती मंगलाकाली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोस्तुते। अद्य अहं सर्वान् नमस्करोमि। पुनः शेखरमाश्रित्य स्वीयं व्याख्यानम् अध्यापनं च अहं कर्तुम् इच्छामि। तदीक्षैव अहं पुनः भवतां पुरतः समागतोऽस्मि। भवतां सर्वेषां प्रतिभागिनाम् आचार्याणां विदुषां सर्वेषाम् अहं हृदयेन स्वागतं व्याहरामि, सर्वान् नमस्करोमि। एवञ्च तत्र मन्येऽहं भवन्तः सर्वे समागताः भवेयुः, अत एव अहं ग्रन्थस्य आरम्भम् अहं करोमि। भवन्तः सावधानाः भवेयुः, सावधानाः भवन्तु, सावधानतया शृण्वन्तु। दिनद्वयं यावत् अवकाशः आसीत्। एकस्मिन् दिने गुरुपूर्णिमा आसीत्, अपरस्मिन् दिने च प्रतिपत्तिथिः आसीत्। अतः अत्र पुनः तावत् तमेव अनुष्ठानम् अहं स्मरामि, यस्य अनुष्ठानस्य बृहती चर्चा अस्माभिः भवतां पुरतः कृता। भवन्तस्तत्र शृण्वन्तु। अद्य शेखर ग्रन्थमाश्रित्य पुनः स्वीयं व्याख्यानम् अहम् आरभे। अद्य भवतां प्रतिभागिनाम् आचार्याणां विदुषां हृदयेन स्वागतं व्याहरन् अहं पुनः अनुतिष्ठामि। तत्र नागेशभट्टेन शेखरग्रन्थे सिद्धान्तकौमुदी ग्रन्थमाश्रित्य तस्याः सिद्धान्तकौमुद्याः विशिष्टं व्याख्यानं शेखरकारेण शेखरग्रन्थे कृतं। तत्र कर्तुरीप्सिततमं कर्म कर्मसंज्ञाविधायकं सूत्रं तदन्तर्गतं सूत्रं कर्मणि द्वितीयानि भीते च ततः तथायुक्तं चानीप्सितमिति इति सूत्रद्वयं कर्मसंज्ञाविधायकम् ईप्सितानीप्सित घटितं तदन्तर्गतं यच्च किमपि सूत्रमासीत् तत् सर्वेषां सूत्राणां शेखरोक्तदिशा मया व्याख्यानं विहितम्। इदानीं तथायुक्तं चानीप्सितम् इति सूत्रस्य व्याख्यानानन्तरम् अकथितं च इदं सूत्रं शेखरग्रन्थे आगतं वर्तते। अतः अकथितं च इति सूत्रमाश्रित्य शेखरोक्तदिशा पंक्तिशः यत्किमपि वर्तते तद्व्याख्यानम् अहम् अनुतिष्ठामि। शेखरकारेण अकथितं च इति सूत्रविषये किं किं व्याख्यातं, प्राचीनैः यत्र किमुक्तं, नव्यैः यत्र अकथितं च सूत्रे किमुच्यते, द्वयोः आचार्योर्मध्ये किमपि वैमत्यम् अथवा वैमत्यमस्ति न वा, एतत् सर्वं मनसि कृत्य अहम् अत्र विषये व्याख्यातुम् इच्छामि व्याचष्टे। तत्र अकथितं च इति सूत्रम्, अत्र सूत्रे पदद्वयं। सर्वप्रथमम् अकथितम् इति एकं प्रथमान्तं पदं, च इति अव्ययपदं समुच्चयार्थकं। चकारात् पूर्वसूत्रतः कर्म इत्येतत् पदम् अस्माभिः गृह्यते। एवञ्च अकथितं कर्मसंज्ञकं भवति इति सामान्यतया सूत्रार्थः सम्पद्यते। चकारात् तथायुक्तं चानीप्सितं कर्तुरीप्सिततमं कर्म इत्यतः समागतं यत् कर्मपदं तत् कर्मपदं पुनः अकथितं च सूत्रे अस्माभिः गृह्यते, अनुवर्त्यते। तच्च कर्मपदं गृहीत्वा सामान्यतया सूत्रार्थस्माभिः क्रियते यत् अकथितं यत् कारकं तत् कर्मसंज्ञकं भवति। यतो हि कारके इति सूत्रस्य अधिकारः आगच्छति,
तस्मात् सूत्रार्थः संपद्यते यत् अकथितं च यत् कारकं तत् कर्म संज्ञकं भवति इति सूत्रार्थः आदौ आगच्छति। तर्हि अकथितम् इत्यस्य कः अर्थः, एवञ्च केन अकथितं, कथम अकथितम्, एतत् सर्वम् अत्र विचार्यं वर्तते। तर्हि कथम अकथितं, केन च अकथितं, सर्वप्रथमम् अकथित शब्दस्य विवरणात् पूर्वं, यतोहि अकथित शब्दः अत्र पारिभाषिकः न तु अप्रधानपरः। क्वचित् कथितम् इत्यस्य अर्थः प्रधानत्वेन क्वचित् गृह्यते, अकथितम् इत्यस्य अर्थः अप्रधानत्वेन क्वचित् गृह्यते। तत्र अकथित शब्दः अत्र अप्रधानवाची इति अत्र विवक्षितं नास्ति, अपितु अकथित शब्दः अत्र पारिभाषिकः, यस्य परिभाषणं स्वयमेव भाष्यकारः करोति यत् अकथित शब्दः अत्र असंकीर्तितपरः। न अकथितम् इत्यत्र अकथित घटक यः कथित शब्दः सः संकीर्तितपरः। संकीर्तितं, कथितम् इत्यस्य अर्थः संकीर्तितं, न कथितम् इत्यस्य अर्थः असंकीर्तितम्। असंकीर्तनम् एव तावत् अकथितम्, न तु अकथित शब्दस्य अर्थः अप्रधानम् इति। यदि अकथित शब्दस्य अर्थः अप्रधानं स्यात् तर्हि दोषः कुत्र स्यात्, यत् कांसपात्र्यां पाणिना देवदत्तः गां दोग्धि इत्याकारकं वाक्यं। कांसपात्र्यां, कांसपात्रीति पात्रविशेषः, तस्यां कांसपात्र्यां पाणिना देवदत्तः गां दोग्धिपयः इत्याकारकं यद् वाक्यं, तस्मिन् वाक्ये सर्वेषां कारकाणां न हि प्रधानक्रियायां क्रमे साक्षादन्वयः, केषाञ्चित् कारकाणां प्रधानक्रियायां साक्षादन्वयः, केषाञ्चित् कारकाणां प्रधानक्रियायां तद्द्वारा अन्वयः। अतः कांसपात्र्याम् इति अधिकरणकारकस्य कर्तृद्वारा क्रियायाम् अन्वयो भवति। यदि कर्तृद्वारा क्रियायाम् अन्वयो भवति तदा कांसपात्री इत्याकारकं यत् सप्तम्यन्तं कांसपात्र्यां तत् अप्रधानवाची। अतः अप्रधानत्वेन अत्रापि अप्रधानत्वेन अकथित शब्दः यदि अप्रधानवाची स्यात् तर्हि कांसपात्र्याम् इत्यस्यापि अधिकरणत्वाविवक्षायाम् अत्र कर्मत्वविवक्षायाम् अप्रधानत्वे सत्वे अत्रापि कर्मसंज्ञा स्यात्। यद् यद् अप्रधानं तत्तत् कारकं कर्मसंज्ञकम्। यदि अकथित शब्दः अप्रधानवाची स्यात्, यद् यद् अप्रधानं कारकं तत्तत् कर्मसंज्ञकं, तर्हि कांसपात्र्यामिति सप्तम्यन्तस्य अधिकरणकारकस्य कर्तृकर्मद्वारा क्रियायाम् अन्वये अप्रधानत्वेन अत्रापि कर्मसंज्ञा स्यात्। अतः अकथित शब्दः अप्रधानपरो नास्ति, अपितु अकथित शब्दः असंकीर्तितपरः इति प्रथमं तावत् सर्वैः ज्ञेयम्। तत्र पुनः करणाकांक्षा भवति। केन असंकीर्तितं, केन असंकीर्तितं, किंच असंकीर्तितं, कथम असंकीर्तितं, एतत् सर्वं तावत् अत्र साकांक्षं वर्तते। केन कथम इति असंकीर्तितं, कस्य असंकीर्तनं भवति, एतत् सर्वं यदि आकांक्षितं साकांक्षं तदा सर्वप्रथमं कासांचित् टीकानां मध्ये एवं भूतः विचारः आगतः यत् केन असंकीर्तितम् इति जिज्ञासायाम् अत्र कासांचित् टीकानां मध्ये इदम् आगतं यत् अपादानेन, अपादानत्वादिना इत्यस्य अर्थः अपादानत्वेन, संप्रदानत्वेन एवञ्च अधिकरणत्वेन असंकीर्तितं चेत् यत् कारकं तत् कारकं कर्म संज्ञकम् इत्युक्तेः तत्र अपादानत्वादिभिः इत्यादि युक्तं वर्तते मूलग्रन्थे। अतएव उक्तं सिद्धान्तकौमुद्याम् अपादानादि अविवक्षितत्वे अपादानाद्यविवक्षायाम्। तर्हि अपादानादि अपादानत्वे असंकीर्तितत्वे अपादानस्य यदा असंकीर्तनं तर्हि अपादानादि
आदिपदेन किंग्राह्यम, आदिपदेन तत्र अपादानं संप्रदानम् अधिकरणम् इति त्रीणि कारकाणि गृहीतव्यानि इति शेखरस्य हार्दं वर्तते। सर्वप्रथमम् अपादानादि विशेषैः अविवक्षितं यत् कारकं तत् कर्मसंज्ञकम् इत्युक्ते अपादानादि आदिपदेन किं ग्राह्यं तदा आदिपदेन ग्राह्यं अपादानं संप्रदानम् अधिकरणम् इति त्रीणि कारकाणि अत्र आदिना गृहीतव्यानि न अन्यानि कारकाणि आदिना नैव गृहीतव्यानि इति शेखराभिप्रायः। किंच कैश्चिद् विद्वद्भिः उच्यते यत् अपादानादि इत्यत्र आदिना न केवलम् अपादानम् अधिकरणं संप्रदानं वा गृहीतव्यम् अपितु अपादानं संप्रदानम् अधिकरणं करणं कर्म कर्ता हेतु इति कैश्चिद् विद्वद्भिः उक्तं वर्तते। पुनः अहं कथयामि केषाञ्चिद् विदुषाम् अयम् अभिप्रायः यत् अपादानादि घटक आदि पदेन अपादानं संप्रदानम् अधिकरणं करणं कर्म कर्ता हेतु इति सप्त गृहीतव्यानि भवन्ति आदिना इति केषाञ्चिद् विदुषाम् अभिप्रायः। नागेशभट्टः कथयति इदं मह्यं न रोचते। केवलम् अपादानादिपदेन अपादानं संप्रदानम् अधिकरणं त्रीणि एव कारकाणि अत्र गृहीतव्यानि। अपादानै अपादानादिभिः तावद् अविवक्षितम्। तर्हि अपादानादिभिः अविवक्षितम् इत्यस्य अर्थः अपादानादि विशेषैः अविवक्षितम्। यदि अपादानादि विशेषैः अपादानत्वेन यद् अपादानं संप्रदानम् अधिकरणं वा यद्यद् विशिष्टं यद्यत् कारकम् इदं कारकत्रयं यदि इदम् एतत् कारकत्रयम् अविवक्षितं तदा असंकीर्तितम् इत्यस्य अर्थः अविवक्षितं। प्रथमं तावद् अकथित शब्दस्य अर्थः असंकीर्तितम्, असंकीर्तितस्य अर्थः तावद् अविवक्षितत्वम्। यदि अपादानादिभिः अविवक्षितं तर्हि केन रूपेण विवक्षितम् इत्यपि जिज्ञासा भवति। यदि अपादानत्वेन अपादानत्वम् अविवक्षितं तर्हि यस्य कस्यचित् पदार्थस्य विवक्षा अपादानत्वेन नास्ति तर्हि केन रूपेण तस्य पदार्थस्य विवक्षा इत्यपि ज्ञेयं भवति। किंच यदि अपादानत्वेन न विवक्षितं तर्हि अविवक्षितम् इत्यस्यापि अत्र इदं ज्ञेयम् अस्ति। यदि अविवक्षितत्वपरः यदि अकथित शब्दः असंकीर्तितत्वं नाम अविवक्षितत्वं तर्हि अविवक्षापि द्वेधा भवति। प्रायः सर्वैः श्रूयते कस्यचित् पदार्थस्य कस्यचित् अर्थस्य अविवक्षा द्वेधा भवति। अविवक्षा सर्वदैव एका विवक्षा प्राप्तिपूर्विका, एका च अविवक्षा सर्वथा अप्राप्तिपूर्विका अविवक्षा। क्वचित् केषुचित् प्रयोगेषु अपादानत्वादि कारकत्रयाणां प्राप्तिः तस्य अपादानत्वादेः अविवक्षा। केषुचित् प्रयोगेषु सर्वथा अप्राप्तिः अपादानत्व संप्रदानत्व अधिकरणत्व एतद् अन्यतमस्य कस्यचित् कारकस्य प्राप्तिः नास्ति तदा सर्वथा अप्राप्तिरेव अविवक्षा पदेन गृहीतव्या। अतएव प्रथमं तावद् इदं विज्ञेयं वर्तते यत् अविवक्षा द्वेधा भवति, प्राप्तिपूर्विका सर्वथा अप्राप्तिपूर्विका। तर्हि प्राप्तिपूर्विका इत्यस्य उदाहरणं गान्धोग्धिपयः। गान्धोग्धिपयः इत्यत्र प्राप्तिपूर्विका अविवक्षा। कस्य कारकस्य प्राप्तिः अत्र गोपदार्थे अपादानत्वं प्रसक्तं तर्हि प्रसक्तस्य अपादानत्वस्य अत्र अविवक्षा। बलिं याचते वसुधाम् इत्यत्र न हि याचनादपायो भवति, यदा ददाति तदा अपायेन युज्यते इति भाष्य प्रामाण्यात् अत्र अपादानत्वस्य संप्रदानत्वस्य किं वा अधिकरणत्वस्य सर्वथा अप्रसक्तिः। अतः बलिं याचते वसुधाम् इत्यत्र कस्यचित्
कारकत्रयस्य विवक्षितस्य कस्यचित् कारकत्रयस्य सर्वथा प्राप्तिरेव नास्ति। अतः अप्राप्ति पूर्विका अविवक्षा बलिं याचते वसुधां प्राप्ति पूर्विका अविवक्षा वर्तते अत्र गां दोग्धिपया। अतः अविवक्षितत्वं द्वेधा तावत् प्रतिपाद्यते। प्रसक्ति पूर्विका अविवक्षा सर्वथा अप्रसक्ति पूर्विका च अविवक्षा इति एतद् रूपेण विवक्षितत्वम् अविवक्षित सूत्रे तावद् विज्ञेयं वर्तते। तर्हि प्रथमं पुनः तावद् एतद् ज्ञेयं यदि अपादानत्वादीनाम् अविवक्षितत्वं केषुचित् पदार्थेषु यथा गान्धोग्धिपयः तत्र गोपदार्थे अपादानत्वस्य अविवक्षा तर्हि एतस्य गोपदार्थस्य केन रूपेण विवक्षा तदा कर्मत्व शक्तिमत्वेन विवक्षा। नागेशः एकाकी नागेशः एवं भूतः आचार्यः यः कथयति यत् गवादि पदार्थानाम् अपादानत्वेन यदि विवक्षितत्वं तदा केन रूपेण गवादि पदार्थानां विवक्षा इति जिज्ञासायां कर्मत्व शक्तिमत्वेन गवादि पदार्थस्य विवक्षा इति केवलम् एकाकी नागेशः एवं तावद् वदति। न केचन अन्ये प्राचीनाः एवं भूताः आचार्याः सन्ति यत् कथयन्ति यत् गवादि पदार्थस्य अपादानत्वेन विवक्षा कर्मत्वेन विवक्षा इति कश्चित् केचनपि प्राचीनाचार्याः एवं न वदन्ति। केवल नागेशः एव एकाकी वर्तते यः कथयति अपादानत्वादीनाम् अविवक्षा एवञ्च कर्मत्वेन विवक्षा यदा गोपदार्थस्य तदैव अकथितं च सूत्रं प्रवर्तते नान्यत्र इति नागेशस्य तावत् प्रतिज्ञा वर्तते। यथाक्रमम् अहं तावत् बोधयिष्यामि। सर्वप्रथम नागेशेन अत्र सूत्रे किं किं प्रतिज्ञातं। नागेशः कथयति अपादानादिपदेन केवलं कारकत्रयं ग्राह्यम् अपादानं संप्रदानम् अधिकरणं गवादि पदार्थानाम् अपादानत्वादीनाम् अविवक्षा तर्हि केन रूपेण विवक्षा इति तदा कथयति नागेशभट्टः कर्मत्व शक्तिमत्वेन अविवक्षा इति। यदि कर्मत्व शक्तिमत्वेन विवक्षा इति द्वितीया तावत् प्रतिज्ञा नागेशस्य। अतएव तत्र बोधेपि तावत् वैमत्यं वर्तते। प्राचीनानां मते गांधोग्धिपयः इत्यस्य बोधः भिन्नः, नागेशमते गांधोग्धिपयः इत्यस्य वाक्यस्य शाब्दबोधः भिन्नः। अतः बोधस्तु तावत् भिन्न भिन्नेव। अतएव यथाक्रमम् अहं तत्र इदानीं पठामि। अस्माभिः तावत् इदम् उपस्थापितं यत् अविवक्षितत्वं द्विधा तावत् प्रतीयते। सर्वथा प्राप्तिपूर्विका सर्वथा अप्राप्तिपूर्विका, कुत्र प्राप्तिपूर्विका कुत्र अप्राप्तिपूर्विका इति यथाक्रमं शेखरे सर्वम् आगमिष्यति। सर्वप्रथमं शेखरकारः अकथितं च सूत्रमादाय तत्र कथयति अपादानादि विशेषैः इति सिद्धांत कौमुदीकारस्य इदं प्रतीकं गृहीत्वा नागेशभट्टः लिखति तत्तद् रूपेण अभासमानैः अपादानादि विशेषैः इत्यस्य विवरणं नागेशभट्टेन क्रियते। तत्तद् रूपेण इत्यस्य अर्थः अपादानत्व रूपेण संप्रदानत्व रूपेण अधिकरणत्व रूपेण अपादानत्व संप्रदानत्व अधिकरणत्वादि रूपेण पदार्थस् अभासमानैः। तत्र गो शब्देन अपादानत्वं न भाषते गांधोग्धिपयः इत्यत्र, तर्हि तत्तद् रूपेण अभासमानत्वे सति तत्तद् रूपेण अभासमानत्वम् एव अविवक्षितत्वं। तर्हि अपादानत्वेन अभासमानं यदि अपादानेन अपादानत्वेन अपादानं न भाषते तर्हि केन रूपेण तत्र भाषते कारकं तदा अग्रे कथयिष्यति अयं नागेशभट्टः कर्मत्व शक्तिमत्वेन कर्मत्वेन वा। अतएव तेषां मते गोकर्मकं पयः कर्मकं दोहनम इति वाक्यार्थबोधः। प्राचीनानां मते दीक्षित प्रभृतीनाम् आचार्याणां मते गो संबंधी पयः कर्मकं दोहनम एतावान् बोधः। तर्हि गो संबंधी पयः कर्मकं दोहनम गोकर्मकं पयः कर्मकं दोहनम इति बोधे तावत् महान् तत्र महद् वैमत्यं वर्तते। यथाक्रमम् अहं बोधयिष्यामि। दीक्षितम् अयं खण्डयिष्यति यद् गोसंबंधी पयकर्मकं दोहनम इद अयं बोधः समीचीनः नास्ति। यथाक्रमं यत् खण्डनम् अयम् आचार्यः करिष्यति। अहं तत्र सर्वप्रथमं ग्रन्थं पठामि, भवन्तः शृण्वन्तु। भट्टः कथयति अकथित शब्दः, अकथित शब्द विषये नागेशः प्रतिपादयितुम् इच्छति। अकथित शब्दस्य कः अर्थः? अकथित शब्दः अत्र असंकीर्तित परः न अप्रधान परः। सर्वप्रथमं नागेशः कथयति अकथित शब्दः अत्र असंकीर्तित परः
न अप्रधान पर। असंकीर्तित इत्यस्य अर्थः अविवक्षित पर, नहीं प्रधाना प्रधान बोधकः। अकथित शब्दः अप्रधानवाची, कथित शब्दः प्रधानवाची इति अर्थः अत्र न गृह्यते, अपितु असंकीर्तितत्वमेव अकथितस्य शब्दस्य अर्थः असंकीर्तितम् इत्यर्थस्तावत् अंगीक्रियते। यदि अप्रधानवाची स्यात् तदा कुत्र दोषः मया उक्तमेव, सर्वेषां कारकाणां प्रधानक्रियायां नहि साक्षादन्वयः, केषाञ्चित् कारकाणां तद्वारा अन्वयः, येषां कारकाणां तद्वारा अन्वयः ते तानि सर्वाण्यपि कारकाणि यदि अप्रधानानि तदा तत्रापि कर्मत्वं स्यात्। तस्मिन् कालेपि अप्रधानत्वेन एतस्य सूत्रस्य प्रवृत्तिः स्यात्। कांसपात्र्यां पाणिना गां दोग्धि एतस्मिन् वाक्ये कांसपात्र्याम् इति अधिकरणकारकस्य साक्षात् क्रियायाम अन्वयाभावात् कर्तृकर्म द्वारा प्रधान क्रियायाम अन्वयात् एतस्य यदि अप्रधानत्वं तर्हि अत्रापि सूत्रस्य प्रवृत्तिः स्यात्। अप्रधानत्वात् अत्र प्रवृत्तिः न स्यात्। अतः अकथित शब्दः असंकीर्तितपरः न तु अप्रधानपरः इत्यादौ विज्ञेयम्। अतएव नागेशभट्टः कथयति अकथित शब्दः असंकीर्तितपरः न अप्रधानपरः। एवञ्च यदि असंकीर्तित परः तर्हि असंकीर्तनम कथम भूतम, अविवक्षितत्वम कथम भूतम, तदा कथयति पूर्व विधि विषय प्रसक्ति पूर्वकम असंकीर्तनम एकम। पूर्व विधि विषय प्रधानत्व संप्रदानत्व अधिकरणत्वादिकारकाणां जे कारकाधिकारे पठितम एतानि कारकाणि एतेषां प्रसक्ति ही तस्य कारकस्य अविवक्षितत्वम् एव असंकीर्तनम् इति प्रथमं तावत् नागेशभट्टः कथयति। पूर्व विधि प्रसक्ति, पूर्व विधि अपादानत्वादि विधि, तर्हि पूर्व विधि विषय प्रसक्ति, पूर्व विधि विषय प्रसक्ति तत्पूर्वकम् असंकीर्तनम्। पूर्वं तावत् कस्यचित् विषयस्य कारकस्य प्रसक्ति केषुचित् पदार्थेषु यथा गांदोग्धिपयः इत्यत्र गोपदार्थे अपादानत्वस्य प्रसक्तिः प्रसक्तस्य अपादानत्वेन अपादानस्य इदानीम् अविवक्षा एव असंकीर्तनम् इति एकम्। अतएव पूर्व विधि विषय प्रसक्ति पूर्वकं तद अविवक्षायाम् तादृश्याम् अविवक्षायां सत्याम् यदि पूर्व विधय विधि प्रसक्ति पूर्वकम अविवक्षा भवति असंकीर्तनम भवति तस्याम अविवक्षायाम इदं सूत्रम प्रवर्तते इति एकम तावद् अस्य सूत्रस्य प्रवृत्ति उद्देश्यम। कस्यचित् अपादानत्वादेः कस्यचित् प्रसक्ति तादृशस्य प्रसक्तस्य पादानत्वादेः अविवक्षायां सत्याम् इदं सूत्रं प्रवर्तते इति एकं तावद् उपजीव्यम् अस्य सूत्रस्य प्रवृत्तौ। किंच सर्वथा द्वितीयम् उपजीव्यं किमस्ति? द्वितीयम् उपजीव्यं सर्वथा पूर्व विषय प्रसक्तौ, सर्वथा पूर्व विषयस्य अप्रसक्तौ। तर्हि पूर्व विधि विषय प्रसक्ति पूर्वकम अविवक्षा एवंच सर्वथा पूर्व विधि अप्रसक्तौ एतस्य सूत्रस्य प्रवृत्तिः। यदा किमपि कारकं तावत् प्रसक्तं न भवति, यद्यत् अपादानादि इति आदिपदेन यद्यद् विवक्षितं कारकं तत् किमपि कारकं यदि प्रसक्तं नास्ति तो सर्वथा अप्रसक्तिरेव अत्र अविवक्षा। तर्हि विवक्षा द्वेधा, प्राप्ति पूर्विका एवंच सर्वथा अप्राप्तिरेव अविवक्षा इति द्वितीयं प्रवर्तते। द्वितीयं सर्वथा पूर्व विधि अप्रसक्तेः एतत् सूत्रं प्रवर्तते इति द्वितीयम् उपजीव्यम्। अतः मन्येऽहं सर्वैः ज्ञातं बलिं याचते वसुधाम् इत्यत्र न अपादानत्वं प्रसक्तं न वा संप्रदानत्वं प्रसक्तं न वा तावद् अधिकरणत्वं प्रसक्तं। नहि याचनाद् अपायो भवति, यदा ददाति तदा अपायेन युज्यते इति भाष्योक्त्या। अतः पूर्व विधि विषयस्य सर्वथा अप्रसक्तौ सत्याम् इदानीम् अविवक्षितत्वं तादृशस्य अविवक्षितत्वस्य सत्त्वे इदं सूत्रं प्रवर्तते इति द्वितीयम् उपजीव्यम्। एवंच अत्र इदानीं
विज्ञेयं यत् उपजीव्यं निरूप्य नागेश भट्टः इदानीं कथयति यदि गांदोग्धिपयः इत्यत्र कश्चित् आचार्यः अपादानत्वस्य प्रसक्तस्य अविवक्षणं न करोति अपादानत्वस्य विवक्षां करोति तदा किं पंचमी भविष्यति न वा तदा नागेश भट्टः कथयति गोपदार्थस्य अपादानत्व विवक्षायां पंचमी भविष्यत्येव अतः गोः पयोदोग्धि इति अपादानत्व विवक्षायां अपादानत्वस्य अविवक्षायां कर्मत्वस्य विवक्षायां गाम दोग्धिपयः एवंच गोपदार्थस्य क्षीरान्वय विवक्षायां पयः अन्वय विवक्षायां गोपदार्थस्य पयान्वय विवक्षायां गोपदार्थस्य संबंधित्वेन विवक्षायां शेषे षष्ठी पयः अन्वयस्य सत्वे यदि गोपदार्थस्य अन्वयः क्रियते पयसि तदा गोपदार्थः संबंधस्य प्रतियोगी संबंध प्रतियोगित्वेन विवक्षायां तत्र षष्ठी एतावता गोः पयो दोग्धि षष्ठ्यन्तमपि साधु गोः पयः दोग्धि पंचम्यन्तमपि साधु गां पयः दोग्धि द्वितीयान्तमपि साधु इति त्रीणि वाक्यानि अत्र आगच्छन्ति। गां दोग्धिपयः कर्मत्व विवक्षायां अपादानत्व अविवक्षायां गोः पयोदोग्धि चैत्रः अत्र अपादानत्व विवक्षायां पयः अन्वय विवक्षायां गोपदार्थस्य पयः अन्वय विवक्षायां संबंध सामान्ये षष्ठी तदा शेषे षष्ठी तदा गोः पयः दोग्धि इति षष्ठ्यन्तं साधु। तर्हि इदानीं यत् प्रथमं वाक्यं वर्तते गां दोग्धिपयः तदेव वाक्यम् अकथितञ्च सूत्रस्य उदाहरणं यदा अपादानत्वम् अविवक्षितं कर्मत्व शक्तिमत्वेन विवक्षितं भवति गोपदार्थस्य विवक्षा तदैव इदं सूत्रं प्रवर्तते कर्म संज्ञां करोति कर्मण द्वितीया च आगच्छति गां दोग्धिपयः। किन्तु इदानीं विचारणीयं श्रीमन्तः सर्वेपि विभावयन्तु अपादानत्वस्य प्रसक्तिः कथं वर्तते कथं गां दोग्धिपयः इत्यत्र अपादानत्वं प्रसक्तम् अपादान संज्ञा कथं प्राप्ता पयः इत्यस्य कर्म संज्ञा कथं प्राप्ता इति आदौ विज्ञेयं तदैव शेखरम् आगमिष्यति अग्रे। तर्हि गां दोग्धिपयः इत्यस्य दुह्धात्वर्थः कः इति आदौ विज्ञेयः। दुह्धात्वर्थः विभागानुकूलव्यापारः दुह्धात्वर्थः विभागानुकूलव्यापारः यदि विभागानुकूलव्यापारः दुह्धात्वर्थः तदा इदं सूत्रम् आवश्यकम्। यदि विभागानुकूलव्यापारानुकूलव्यापारः एवं भूतः धात्वर्थः विवक्षितः व्यापारद्वय घटितः तदा अकथितञ्च सूत्रम् आवश्यकं न वा इति विचारयिष्यते। किन्तु इदं सूत्रम् आवश्यकं चेत् कस्मिन् पक्षे तदा एकव्यापारार्थकत्वपक्षे इदं सूत्रम् आवश्यकं व्यापारद्वयार्थकत्वपक्षे इदं सूत्रं नावश्यकं। तर्हि एकव्यापारार्थकत्वपक्षः विभागानुकूलव्यापारः विभागानुकूलव्यापारः इत्यत्र यः व्यापारः सः व्यापारः कस्य वर्तते गोः व्यापारः गोपालस्य वा व्यापारः। अतएव अहं तावत् इदानीं कथयामि गां दोग्धिपयः इत्यत्र यदा दुह्धातोरर्थः क्षरणानुकूल विभागानुकूल व्यापारः यदि विभागानुकूल व्यापारः तर्हि व्यापारः कस्य वर्तते यतोहि गौः अपि व्यापारं करोति गौः व्यापारं करोति पयस्त्यजति त्यजन व्यापारः गो इत्यस्य वर्तते गौः इति त्यजति पयः त्याजयति तावद् गोपालः अतः त्यजनोपसर्जनं त्याजनं धात्वर्थः इदानीं न विवक्षितः। यदि त्यजनोपसर्जनं त्याजनं धात्वर्थः विवक्षितः स्यात् विभागानुकूल व्यापारानुकूलव्यापारः तदा मन्येऽहम् इदं सूत्रं नावश्यकं भविष्यति अग्रे अस्माभिः कथयिष्यते। अद्य विभागानुकूलव्यापारः एवं भूते धात्वर्थे अंगीकृते अयं व्यापारः चैत्रस्य गोपालस्य वर्तते। यदि गोपालः गांदोग्धिपयः तर्हि गोपवृत्तिव्यापारः इदानीं विभागानुकूलव्यापारः व्यापारपदेन गोपवृत्तिव्यापारः गृहीतव्यः। तेन व्यापारेण विभागः उत्पद्यते विभागस्तावत् फलं वर्तते। यदि विभागः उत्पद्यते तर्हि फलतावच्छेदकसम्बन्धेन अयं विभागः पयसि वर्तते। फलतावच्छेदकसम्बन्धेन फलान्वयी यद् भवति तदेव कर्मसंज्ञकं भवति।
भवद्भिर्विज्ञेयं फलतावच्छेदकसम्बन्धेन फलान्वयी यत्तत्कर्मसंज्ञकं भवति। तर्हि फलतावच्छेदकसम्बन्धेन फलान्वयी वर्तते पयः। गामदोग्धिपयः इत्यत्र दूधात्वर्थः विभागानुकूलव्यापारः विभागः फलतावच्छेदकसम्बन्धेन पयसि वर्तते। अतः फलतावच्छेदकसम्बन्धेन फलान्वयी किमस्ति पयः। अतः पयसः कर्मसंज्ञा कर्तुरीप्सितमं कर्मसूत्रेण भवति। किन्तु अयं विभागः कुत्र तिष्ठति? अयं विभागः अवधित्व संसर्गेण गवि तिष्ठति। श्रीमद्भिर्विज्ञेयम् अयं विभागः यः दूधात्वर्थः विभागः सः विभागः अवधित्व संबंधेन गवि तिष्ठति। यदि फलाश्रयस्य कर्मसंज्ञा स्यात् फलाश्रयस्य कर्मसंज्ञा स्यात् तो यथा फलाश्रयता वर्तते तथैव फलाश्रयता गवि अपि वर्तते। किन्तु गोपदार्थस्य कर्मसंज्ञा कर्तुः यतोहि फलतानवच्छेदक अवधित्व संसर्गेण अयं विभागः गवि वर्तते। फलतावच्छेदक समवाय संबंधेन अयं विभागः प्रतियोगित्व संसर्गेण वा अयं विभागः न तावत् गवि वर्तते। गवानुयोगिक पयः प्रतियोगिकः अयं विभागः। अतः फलतावच्छेदक प्रतियोगित्व समानाधिकरण समवाय संबंधेन अयं विभागः तिष्ठति गवि न तावत् अयं विभागः तिष्ठति पयसि न तावत् गवि। गवि तावत् अयं विभागः विभागस्य दुष्टत्वात् गवि अपि वर्तते पयस्य अपि वर्तते। किन्तु पयसि फलतावच्छेदक प्रतियोगित्व समानाधिकरण समवायेन न फलता अनवच्छेदक संबंधेन अवधित्व संसर्गेण अथवा अनुयोगित्व समानाधिकरण समवाय संबंधेन फलतानवच्छेदक संबंधेन अयं विभागः गवि वर्तते। अतः गोपदार्थस्य कर्म संज्ञा न भवति। फलतानवच्छेदक संबंधेन फलाश्रयस्य सत्वात् फलतावच्छेदक संबंधेन फलाश्रयः यद्वर्तते कः पयः। अतः पयसः कर्म संज्ञा सिद्धा गो इत्यस्य कर्म संज्ञा न सिद्धा। किन्तु अपादानत्वं कथं प्राप्तम् इत्यपि विचार्यम्। भवद्भिः ज्ञायते एव कि नाम अपादानत्वम्। अपादानस्य किं स्वरूपं जल किं लक्षणं जल लक्षणं गामदोग्धिपयः इत्यत्र गो इत्यत्र लक्षणं संप्रसक्तं भवति। अतएव अपादानत्वस्य विवक्षा भविष्यति। यदि प्रसक्तिरेव न अपादान लक्षणं गच्छत्येव नहीं तर्हि कथम अपादानत्वस्य प्रसक्तिः यस्य अविवक्षा इदानीं कर्तव्या भवति। अतः अपादानस्य किं लक्षणमिति जिज्ञासायां सर्वप्रथमम् अपादानलक्षणम् अस्माभिरुच्यते। व्यापारानाश्रयत्वे सति विभागाश्रयत्वम् अपादानस्य सामान्यमिदं लक्षणं वर्तते। भवद्भिः इदानीं विज्ञेयं सति विभागाश्रयत्वम् अपादानत्वम्। यत्र व्यापारः न तिष्ठति विभागानुकूल व्यापारः इत्यत्र यः गोपवृत्ति व्यापारः सः व्यापारः न तु गवि। अतः व्यापारस्य अनाश्रयत्वमपि वर्तते गवि एवञ्च विभागाश्रयत्वमपि गवि वर्तते। अतः गोपदार्थे अपादानस्य स्वरूपं लक्षणं गच्छति। पुनः अहं कथयामि अपादान लक्षणं विभागाश्रयत्वे सति व्यापारानाश्रयत्वम् व्यापारानाश्रयत्वे सति विभागाश्रयत्वं वा। तर्हि व्यापारानाश्रयत्वं व्यापारः यत्र न तिष्ठति तर्हि गोपवृत्तिव्यापारः गवि न तिष्ठति। अतः अयं गोपदार्थः व्यापारानाश्रयीभूतः किञ्च विभागाश्रयीभूतः। अतः विभागाश्रयत्वेन व्यापारानाश्रयत्वेन च अयं गोपदार्थः अपादानलक्षणसंज्ञकः। यदि अपादान संज्ञकः तर्हि इदानीम् अपादानत्वेन अपादाने पंचमी सूत्रेण पंचमी प्राप्ता आसीत्। किन्तु अपादानत्वस्यत्र अविवक्षा क्रियते। कर्मत्व शक्तिमत्वेन एतस्य गोपदार्थस्य विवक्षा क्रियते। अतएव कर्म अकथितञ्च सूत्रेण एतस्य कर्म संज्ञा भवति। एवञ्च कर्मणि द्वितीया सूत्रेण द्वितीया आगच्छति येन सिद्धति गामदोग्धिपदा पयः। अतएव नागेशभट्टः सः कथयति अपादानत्वादि विवक्षायां पंचमी एव अपादानत्वस्य विवक्षायां पंचमी एव। तर्हि अपादानत्वाद्य विवक्षायां पंचम्याद्येव इति नागेशभट्टस्य आशयः। यदि अपादानत्वेन विवक्षा क्रियते तदा गोः पयो दोग्धि इति रूपं साधु। किन्तु प्राचीनैरुच्यते। इदानीं प्राचीनैः साकं वैमत्यम् आगतम्। प्राचीनैः गामदोग्धिपयः प्राचीनैः इत्यस्य अर्थः भट्टोजीदीक्षितप्रभृतिभिः
भट्टो दीक्षित प्रभृति वीराचार्य प्रौढ़ मनोरमायाम उक्तम गांधोग्धिपय इत्यस्य गो संबंधी पय कर्मकम दोहनम इति वाक्यार्थ बोधः दीक्षितेन अंगीकृतः प्रौढ़ मनोरमाया गो संबंधी पय कर्मकम दोहनम चैत्र कर्तिकम गो संबंधी पय कर्मकम दोहनम इति बोधः दीक्षितेन अंगीकृतः। नागेश भट्टः कथयति अयं बोधः न स्वीकर्तव्यः अस्माभिः। कथम दीक्षितेन एतावान् बोधः अंगीकृतः तत्र उपजीव्यं किमासीत्। कथम दीक्षितेन गो संबंधी पय कर्मकम दोहनमिति बोधः गां दोग्धि पय इति वाक्याद् अंगीकृतः। तत्र उपजीव्यं कारणम् इदमेव दीक्षितेन अंगीकृतं यत् अपादानत्वेन चेद अविवक्षा जाता तर्हि अपादानत्वस्य अविवक्षायां सत्यां कस्यचित् कारक विशेषस्य अविवक्षायां सत्यां स्वयमेव संबंधित्वेन विवक्षा इदानीम् आगता। क्रिया संबंधित्वेन विवक्षा आगता। गो पदार्थस्य क्रियान्वयित्वेन अपादानत्वम् अविवक्षितं तर्हि संबंध शेष सामान्येन संबंध सामान्येन स्वयमेव विवक्षा भवति। यदि कस्यचित् संबंध सामान्यतया सर्वेषु कारकेषु स्थलेषु सर्वत्रापि षष्ठी प्राप्ता भवति। यथा देवदत्तः तण्डुलं पचति, यदि तण्डुलस्य कर्मत्वेन विवक्षा न स्यात् तर्हि षष्ठी भविष्यति, शेषे षष्ठी। यतो हि कारक प्रातिपदिकार्थ व्यतिरिक्ता, यदि कारकत्वेन विवक्षा नास्ति तदा कारक व्यतिरिक्तः एव शेषः, तर्हि शेषत्वम् आगतं, शेषे षष्ठी प्राप्ता भविष्यति इति तादृशम् उपजीव्यं मनसि कृत्य इदानीं दीक्षितः बोधयितुम् इच्छति। दीक्षितः कथयति यदि अपादानत्व विशेषस्य अविवक्षा जाता तदा कारकत्वस्य अविवक्षायाम् इदानीं कारक व्यतिरिक्तः शेषः आगतः। यतो हि कारकत्वं विवक्षितं नास्ति, अपादानत्वं विवक्षितं नास्ति। यदि अपादानत्व कारक विशेषभूतत्वम् अविवक्षितत्वं तदा इदानीं कारक व्यतिरिक्तत्वेन शेषत्व विवक्षा इदानीम् आगता। अतः शेषत्व विवक्षायां षष्ठी प्राप्ता। षष्ठी प्राप्तां षष्ठीं बाधनार्थम् अकथितं च सूत्रम्। यदि प्राप्तां षष्ठीं बाधनार्थम् इदं सूत्रं तदा उत्सर्गशास्त्रेण अकथितं च तावद् अपवादभूतं सूत्रं शेषे षष्ठीति सामान्यशास्त्रम्। तर्हि अपवादभूतं सूत्रं जं सूत्रं बाधित्वा आगच्छति उत्सर्गशास्त्रस्य यो हि अर्थः तं सूत्रं बाधित्वा चेदागच्छति तदा बोधे स एव पदार्थः भासते इति दीक्षितस्य आशयः। यदि षष्ठी शेषे इति सूत्रं बाधित्वा अकथितं च सूत्रं प्रवर्तते तदा षष्ठी शेषे इति सूत्रस्य प्राप्तौ सत्यां यो हि शाब्दबोधः भवति सः शाब्दबोधः अकथितं च इति अपवादसूत्रप्रवृत्तिद्वारापि भविष्यति। अतः षष्ठी बाधनत्वेन षष्ठी बाधकत्वेन यतः इदं सूत्रं षष्ठी सूत्रस्य बाधकं षष्ठी विधायकस्य बाधकम् अतएव षष्ठी बाधकत्व संभावनायाम् एव इदं सूत्रं तावद् प्रवर्तते। अतः अत्र द्वितीयायाः अर्थः सम्बन्धः। यदि सम्बन्धः द्वितीया षष्ठी बाधकत्वात् गोपदोत्तर या द्वितीया वर्तते तस्याः द्वितीयायाः अर्थः सम्बन्धः। यतः अकथितं च इदं सूत्रं षष्ठी बाधकत्वात् विशेषसूत्रेण उत्सर्गस्य बाधकत्वात् षष्ठी शेषेति उत्सर्गशास्त्रम् अकथितं च इति अपवादशास्त्रम् अपवादसूत्रेण सामान्यसूत्रं बाधते इति बाध्यते। अतः षष्ठी बाधकत्वेन षष्ठ्याः यो अर्थः सः अर्थः द्वितीयायाः भविष्यति। अतः इति सर्वं मनसि कृत्य दीक्षितेन इदानीं षष्ठी बाधकत्वात् अस्य वाक्यस्य बोधाङ्गीकृतः गो सम्बन्धी पयः कर्मकं दोहनं चैत्रकर्तृकम् एतावान् बोधः। यतो हि षष्ठी बाधकमिदं सूत्रम् अतएव यदि षष्ठी स्यात् तदा संबंधस्य प्रतीतिः स्यात्। षष्ठीं बाधित्वा इदं सूत्रम् आगतम्। अतः अत्र द्वितीयायाः अर्थः सम्बन्धो भविष्यति। अतः गो सम्बन्धी पय कर्मकं दोहनम् इति दीक्षित प्रभृतीनाम् आचार्याणां मतम्। इदानीं नागेशः प्राचीनोक्त मतं प्रति कटाक्षं कुर्वन् आह शेखरे। दीक्षित प्रभृतीनाम् आचार्याणां जन्मतं तन्मतं कटाक्षयन् आह कटाक्षं कुर्वन्ति नागेशभट्टः कथयति इदं मतं प्राचीनोक्तं न समीचीनं। कथं न हि केवलं षष्ठ्यपवाद मात्रेण
कस्याश्चित् विभक्तेः अर्थः सम्बन्धः भवति। केवलं षष्ठ्यपवाद मात्रेण कस्याश्चित् विभक्तेः अर्थः सम्बन्धः भवति। यदि केवलं षष्ठ्यपवाद मात्रेण विभक्तेरर्थः संसर्गस्य षष्ठीं बाधित्वैव सर्वासां विभक्तीनां प्रवृत्तिः, द्वितीया विभक्तिरपि षष्ठीं बाधित्वा प्रवर्तते। अतः कटं करोति इत्यादावपि संबंधी एतावान् बोधो भविष्यति। अतः कटकर्मकं बोधो भवति, कट संबंधी इति बोधो न भवति। अतः न केवलं षष्ठ्यपवाद मात्रेण अपवाद मात्रेण कस्याश्चित् विभक्ते संबंधो अर्थः। अतः अत्र कथं भूतः बोधो भविष्यति तदा नागेश भट्टः कथयति अपादानत्वस्य अविवक्षायाम् अपादानत्वादिकारकस्य अविवक्षायां सत्याम् एतत् सूत्रं प्रवर्तते न हि एतावान् अकथितं च सूत्रस्य अर्थः अपितु अपादानत्वाद्य विवक्षायां कर्मत्व शक्तिमत्वेन विवक्षायाम् इदमपि विज्ञेयम् दीक्षित प्रभृतिभिः आचार्यैः एतस्य सूत्रस्य वाक्यार्थबोधे कर्मत्वेन विवक्षायाम् इति न योजितम्। नागेशः सूत्रार्थे इदं योजयति, सः कथयति न एतावान् सूत्रार्थः यः सूत्रार्थः दीक्षितेन कृतः अपादानादि विशेषैर अविवक्षितं कारकं कर्म संज्ञकं न हि सूत्रार्थः एतादृशः अपितु सूत्रार्थः अपादानादि विशेषैर अविवक्षितं कर्मत्वेन विवक्षितं यत् कारकं तत्कर्म संज्ञकं दुहादीनां धातूनां योगे एतावान् सूत्रार्थः नागेश भट्टः एतावन्तं सूत्रार्थम् अंगीकरोति नागेश भट्टः। यदि एतावान् सूत्रार्थः नागेशैः अंगीक्रियते तदा कर्मत्व विवक्षायाम् इदं सूत्रं प्रवर्तते। यथा कटं करोति इत्यत्र कर्तुरीप्सितमं कर्म सूत्रेण कटस्य कर्म संज्ञा भवति, एवंच कर्मत्व शक्तिमत्वेन विवक्षायां कर्मणि द्वितीया प्रवर्तते। तथैव इदमपि सूत्रं गोपदार्थस्य अपादानत्व विवक्षायां कर्मत्वेन विवक्षितायाम् एते अनेन सूत्रेण कर्म संज्ञा भवति। तादृशं कर्मत्वम् उपजीव्य कर्मणि द्वितीया प्रवर्तते, अन्यथा कर्मणि द्वितीया सूत्रस्य वैरूप्यम् आगमिष्यति। दीक्षित मते संबंधत्वेन कर्मत्वस्य प्रतीतिः भविष्यति, नागेश मते कर्मत्वेन कर्मत्वस्य प्रतीतिः भविष्यति, महान दोषः अग्रे आगमिष्यति। अतः नागेशः कथयति संबंधत्वेन कर्म संज्ञा न भवति, कर्मत्वेन विवक्षायां कर्म संज्ञा भवति। अतएव नागेश भट्टः शेखरे उल्लिखति, भवद्भिः द्रष्टव्यः शेखर ग्रन्थः। नागेशः कथयति अपादानादि विवक्षायां पंचमी एव अपादानाद्य अविवक्षायां केन रूपेण विवक्षायाम् इदं सूत्रं प्रवर्तते इति जिज्ञासायां नागेश भट्टः कथयति कर्मत्वेन गृहाण। इयं पंक्तिः कर्मत्वेन गृहाण केन रूपेण विवक्षायाम् इदं, यदि अपादानत्व विवक्षायां तदा केन रूपेण विवक्षायाम् इदं सूत्रं प्रवर्तते इति जिज्ञासायां नागेश भट्टः कथयति कर्मत्वेन विवक्षायाम् इदं सूत्रं प्रवर्तते। अतः कर्मत्वे विवक्षिते जाते अकथितं च सूत्रं यदि प्रवर्तते तदा गो कर्मकं पयः कर्मकं दोहनम चैत्र कर्तृकम एतावान् बोधा नहीं गो संबंधी पयः कर्मकम दोहनम यत् प्राचीनैः बोधा अंगीकृतः सा बोधा नांगीकर्तव्यः। अतएव नागेश भट्टः शेखरे लिखति कर्मत्व विवक्षायाम् इदं सूत्रं प्रवर्तते नहीं संबंधत्व विवक्षायाम् एत अनेन सूत्रेण कर्म संज्ञा भवति इति अभिप्रायः। अतएव कथं यदि कर्मत्व विवक्षा भवति कस्यचित् कारकस्य, यथा भवद्भिः विज्ञेयं कटं करोति इत्यत्र कटं करोति इदं वाक्यं वर्तते। अत्र कट पदार्थस्य कट प्रातिपदिकार्थस्य कर्म संज्ञा कर्तुरीप्सित तमं कर्मिति सूत्रेण भवति। तर्हि कर्तुरीप्सित तमं कर्मिति सूत्रेण कटं करोति चैत्रः इत्यादौ यदि कट प्रातिपदिकार्थस्य कटार्थस्य कर्म संज्ञां करोति तदा कर्म संज्ञा किं वैचित्र्यम् आगमिष्यति कट पदार्थे विभावयन्तु। कटं करोति इति कट एवं भूतः यः प्रातिपदिकार्थः तस्य प्रातिपदिकार्थस्य यदि कर्तुः सूत्रेण कर्म संज्ञा क्रियते तदा तस्मिन् प्रातिपदिकार्थे किं वैचित्र्यम् आगमिष्यति, तदा इदमेव वैचित्र्यम् आगमिष्यति यत् कर्तुरीप्सितमं कर्म इदानीं
कट रूप कटपदेनुपस्थापितः यः प्रातिपदिकार्थः तं प्रातिपदिकार्थम इदानीं निर्दिशति यत् कटरूपः प्रातिपदिकार्थः इदानीं कर्म संज्ञायां जातायां कर्मत्व शक्तिमान जाता। यदि कटम करोति इत्यत्र कट इत्यस्य कर्तुरीप्सितमं कर्म सूत्रेण कर्म संज्ञा न स्यात् तदा अयं प्रातिपदिकार्थः कर्मत्व शक्तिमान इति बोधः न स्यात्। तर्हि अनेन सूत्रेण कर्म तम तम प्रातिपदिकार्थम कर्मत्व शक्तिमान इति प्रातिपदिकार्थम बोधयति। अयं प्रातिपदिकार्थः कर्मत्व शक्तिमान, अयं प्रातिपदिकार्थः कर्मत्व शक्तिमान सम एव कर्मत्व शक्तिमंतम आश्रित्य कर्मण द्वितीया सूत्रम प्रवर्तते। इदम लिखति नागेश भट्टः, इदम तत्वम लिखति नागेश भट्टः कारकत्व व्याप्य संज्ञानाम। नागेश भट्टस्य इयं पंक्तिः द्रष्टव्या। कथं प्रतिपादयति, प्राचीनं कथं खण्डयति। कटम करोति इत्यत्र बोधः प्राचीनैः क्रियते कटकर्मकम्, गां दोग्धिपयः इत्यत्र गोसम्बन्धी। तर्हि उभयोः तावद् वैषम्ये उपजीव्यं किमपि न तावद् मिलति। यदि कर्तुरीप्सितमं कर्मसूत्रं प्रातिपदिकार्थस्य कर्मत्व शक्तिमत्वं बोधयति तर्हि अकहितञ्च सूत्रमपि इदं तद्वदेव इदमपि सूत्रं कर्म संज्ञां करोति गोपदार्थस्य तदा गो इति शब्देन उपस्थापितः अर्थः कर्मत्व शक्तिमान इदमपि सूत्रं बोधयति। यदि तेन सूत्रेण कर्मत्व शक्तिमत्व बोधिते कर्मकं बोधः तेन बोधिते भवति कटकर्मकं तदा अनेन सूत्रेण कर्मत्व शक्तिमत्वे बोधिते गो कर्मकम् इति बोधः कथं न भविष्यति। वैषम्ये किमपि बीजं नास्ति इति प्रतिपादयति। द्रष्टव्यं संज्ञानां पंक्तिः वर्तते कारकत्व व्याप्य संज्ञा। कारकत्व व्याप्यं किं वर्तते, कर्मत्वं करणत्वं अधिकरणत्वं संप्रदानत्वं अपादानत्वं एतत् सर्वं कारकत्व व्याप्यं वर्तते। कारकत्वं च व्यापकं। तर्हि कारकत्व व्याप्य संज्ञानां कर्मादि संज्ञानां कर्म करण अधिकरण संप्रदानादीनां स्वबोध्यार्थे कट इत्याकारक प्रातिपदिकेन यः बोध्यः अर्थः जस्य कारकत्व व्याप्य संज्ञा इदानीं विवक्षिता। यदि कटम करोति इत्यत्र कट इत्यस्य प्रातिपदिक कट इति प्रातिपदिकेन उपस्थापितस्य अर्थस्य कर्मत्व कारकत्व व्याप्य संज्ञा विवक्षिता तदा कटेन यः अर्थः बुध्यते तद कटपद बोध्यार्थे कारकत्व व्याप्य संज्ञानां स्वबोध्यार्थे कर्मत्वादि शक्तिमान इति नागेश भट्टः कथयति। कारकत्व व्याप्य संज्ञानां कारकत्व व्याप्या संज्ञा कर्म करण अधिकरण संप्रदानादि संज्ञानां स्वबोध्यार्थे कर्मत्व शक्तिमत्व बोधकत्वात्। कारकत्व व्याप्य संज्ञा कर्मत्व शक्तिमत बोधिका स्वबोध्यार्थे जस्य प्रातिपदिक संज्ञा चिकीर्षिता तत्पदेन उपस्थापिते अर्थे कटम करोति इत्यत्र कट पदार्थस्य प्रातिपदिक संज्ञा कर्म संज्ञा चिकीर्षिता स्थापिते कट पदार्थे इदानीं कर्म संज्ञा बोधयति यद अयं प्रातिपदिकार्थः अयं बोध्यर्थः कर्मत्व शक्तिमान। यदि कर्मत्व शक्तिमान कारकत्व व्याप्य संज्ञा बोधयति कट इति प्रातिपदिकार्थः कर्मत्व शक्तिमान इति बोधयति तदा कटकर्मकम् इति बोधः। तदा गां दोग्धिपयः इत्यत्र गोपदार्थः कर्मत्व शक्तिमान इत्यपि अकथितञ्च सूत्रेण विहिता कारकत्व व्याप्य कर्म संज्ञा या विहिता सा कर्म संज्ञा इदानीं बोधयति गोपद बोध्यार्थे इदानीं कर्मत्व शक्तिमान अयं बोध्यार्थः इति बोधयति। तदा कथं न गो कर्मकम् इति बोधः, कथम एकत्र कटकर्मकम् एकत्र गो संबंधी बोधः, उभयत्रापि यथा कटकर्मकं तथा गो कर्मकं बोधः इति नागेशः इदानीं कथयति। अत्र विषये दीक्षितेन यद्वैमत्यम् उपस्थापितं तत् इदानीं खण्डयति, जुक्त्या खण्डयति। जुक्तिं ददाति नागेशः। कारकत्व व्याप्या या संज्ञा यस्य कस्यचित् संज्ञां भवति, यस्य कस्यचित् पदार्थस्य संज्ञा भवति, सा संज्ञा तस्मिन् तस्मिन् अर्थे तत्तत् शक्तिमत्वं बोधयति। अतः यथा तत्तत् शक्तिमत्व बोधनेन
तत्तत् कर्मकं बोधः भवति तदा अनेनापि सूत्रेण गोपदार्थे कर्मत्व शक्तिमत्व बोधनात् गोपदार्थस्य गोकर्मकम् एतावान् बोधो तदवत् भविष्यति अत्र वैषम्ये किमपि बीजं नास्ति इति नागेश भट्टेन महता तावत् समारंभेण इदं पितम् अगे अतएव अग्रे नागेशा कथयति बोधोपि तेन रूपेण बोधोपि तथैव यतः अकथितञ्च सूत्रेण किं करोति स्वबोध्यार्थे कर्मत्व शक्तिमत्वं बोधयति गोपदेन उपस्थापितः यः अर्थः बोध्यः अर्थः सः अर्थः कर्मत्व शक्तिमान् इति अकथितञ्च सूत्रेण विहिता कर्म संज्ञा बोधयति यदि कर्मत्व शक्तिमत्व बोधनेन अन्यत्र तत्तत् कारकं तत्तत् करणकं तत्तत् कर्मकं बोधो भवति तर्हि अत्रापि बोधो तथैव अत्रापि गो कर्मकम् अयमेव बोधो भविष्यति न गो संबंधी बोधः अतः तावद् सः बोधः इदानीं न स्वीकर्तव्यः बोधः स्वीकर्तव्यः अतएव तावत् कथयति नागेशभट्टः बोधोपि तथैव एवञ्च प्राचीनेन यदुक्तं तत्तच्छास्त्र कर्तुरीप्सितमं कर्मिति कर्म संज्ञामुपजीव्य कर्मणि द्वितीया यदि सूत्रं न स्यात् तदा किं भविष्यति कर्तुरीप्सितमं कर्म कर्मणि द्वितीया सूत्रस्य भावे सर्वत्र षष्ठी प्राप्ता सर्वत्र संबंध विवक्षायां शेषत्व विवक्षायां सर्वत्र षष्ठी प्राप्ता अतः षष्ठी सर्वत्र प्राप्ता ताम षष्ठीं बाधनार्थम एव षष्ठीं बाधितुम एव कर्तुरीप्सितमं कर्म कर्मणि द्वितीया सूत्रस्य आरंभः यदि केवलं षष्ठी बाधनात् तत्तासां तासां विभक्तीनां यदि संबंधः बोधः स्यात् तर्हि सर्वासां विभक्तीनां तत्तत् संबंधः बोधः स्यात् कट संबंधीति बोधः स्यात् यदि कर्तुरीप्सितमं कर्मिदं सूत्रं षष्ठीं बाधित्वा प्रवर्तते तत्र कट संबंधीति बोधो न भवति षष्ठी बाधनादपि बोधो न भवति यदि अकथितं च इदं सूत्रं षष्ठी प्रवाद्य प्रवर्तते तदा अनेन सूत्रेण कर्म संज्ञाया विधाने गो संबंधीति बोधः कथं भविष्यति इति नागेशभट्टः इदानीं लिखति भवन्तः शृण्वन्तु तत्तच्छास्त्रा भावे तत्तच्छास्त्रा माने तत्तत् कर्मादि संज्ञा विधानाभावे व्याकरण संज्ञा अपादान संज्ञा एतानि सूत्राणि न क्रियते तदा सर्वत्र षष्ठी प्राप्त्या तर्हि सर्वत्र षष्ठी प्राप्ता सर्वासां विभक्तीनां तद अपवादत्वेन षष्ठी अपवादत्वेन सर्वाः विभक्तयः षष्ठी बाधनार्थाः एव आगताः अतः सर्वानां षष्ठी बाधनत्वेन तत्तद अपवाद मात्रेण केवलं षष्ठ्यपवाद मात्रेण न तासां विभक्ति संबंध बोधकत्वं युक्तम् अन्यथा कर्मणि द्वितीया इति सूत्रे वैरूप्यम् आगमिष्यति वैरूप्यं कथं केनापि सूत्रेण कर्म संज्ञा स्यात् अकथितं च सूत्रेण कर्म संज्ञा स्यात् तथा युक्तं वा इति सूत्रेण कर्तुरीप्सितमम् अधिसिंह केनापि सूत्रेण कर्म संज्ञा स्यात् केवलं कर्म संज्ञा स्थले द्वितीया विधानाय एकमेव सूत्रं वर्तते कर्मणि द्वितीया न एवं भिन्नं सूत्रं यत् तथा युक्तम् एतस्य कर्म संज्ञायाः कृते एतत् सूत्रीय कर्म संज्ञायाः कृते कर्मणि द्वितीया भिन्नं कर्तुरीप्सितमं कर्म एतस्य कृते कर्मणि द्वितीया भिन्नम् इति वैरूप्यं नास्ति कथं सर्वासां कर्म संज्ञानां एकमेव बोधः कर्मत्व शक्तिमत्वेन अतः कर्मत्व शक्तिमत्वेन सर्वत्र बोधः अतएव एकेन कर्मणि द्वितीया इति सूत्रेण सर्वत्र गतार्थता भवति यदि अकथितं च सूत्रेण कर्मत्वेन बोधः न स्यात् संबन्धत्वेन बोधः स्यात् तर्हि संबन्धत्वेन बोधस्थले द्वितीया विधानाय कर्मणि द्वितीया पृथक सूत्रं करणीयं भविष्यति यतोहि कर्मणि द्वितीया कर्मत्वबोधे सूत्रं प्रवर्तते न तो संबंधबोधे प्रवर्तते यदि अनेन सूत्रेण कर्म संज्ञाया विधाने संबंधस्य प्रतीतिः स्यात् तदा संबंधत्वेन द्वितीया विधानाय कर्मणि द्वितीया भिन्नं स्यात् अतः वैरूप्यम् आगमिष्यति भिन्नं सूत्रं करणीयं भविष्यति अतएव नागेशभट्टः कथयति कर्मत्वेन बोधः न संबंधत्वेन बोधः अतएव कर्मणि द्वितीया इति सूत्रे न किमपि वैरूप्यम् एकेन सर्वत्र जेन केनापि सूत्रेण विहितानां कर्म संज्ञानां विषये
एकेन द्वितीया विधायकेन सूत्रेण सर्वत्र द्वितीया सिद्धा अन्यथा अकहितञ्च सूत्रेण विधीयमान कर्म संज्ञा विषये यदि बोधा भिन्न स्यात् तदा कर्मत्व शक्तिमत्वेन विधीयमान कर्म संज्ञा विषये कर्मण द्वितीया सूत्रस्य चारितार्थे अत्र न प्रवृत्तिः स्यात् तस्मात् कर्मण द्वितीया सूत्रस्य आवृत्तिः करणीया भविष्यति भिन्नं सूत्रं करणीयं भविष्यति अतः वैरूप्यम् आगमिष्यति अतः वैरूप्यं न स्यात् तदर्थं गोकर्मकं पयः कर्मकं एतावान् बोधः कर्तव्यः तत्र भवद्भिः श्रुतम् अकथितञ्च सूत्रविषये यत् सारतत्त्वं मया उपस्थापितं यतो हि तत्र अपादानादि विशेषैः अविवक्षितत्वम् एनमादाय किञ्च तत्र अविवक्षा पूर्विका सर्वथा अप्राप्त पूर्विका वा एवंच तत्र बोधः नागेशेन कथम अंगीकृतः दीक्षितेन कथम अंगीकृतः उपजीव्यं च किं वर्तते एतत् सर्वं मया इदानीम् अत्र प्रतिपादितं पुनः श्वः यथाक्रमं यथा कालं पुनः तावत् शेखरस्य व्याख्यानं भविष्यति अहं नमस्कृत्य अत्रैव अहं विरमामि।